नमो भगवते वासुदेवाय कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अथ दशमोऽध्याय नारदवाच भक्तियोगस्य तत्सर्वम् अन्तरायतयार्भकमन्यमानो ऋषिकेशं स्मयमानवाचः प्रह्लादवाच मामां प्रलोभयोत्पत्त्या सक्तं कामेषु तैर्वरे तत्सङ्गभीतो निर्विण्णं मुमुक्षुस्तामुपाश्रितः मृत्युलक्षणयज्ञासुरभक्तं कामेषु चोदयात् भवान् संसारबीजेषु हृदयग्रन्थिषु प्रभो नान्यथा ते किल गुरो घटेत् करुणात्मना यस्ताशिष आशास्ते न स भृत्य स विपणेक आशासानो न विभृत्य स्वामिन्यशुषात्मना न स्वामी भृत्यत स्वाम्य यच्छन् योरातिचाशुषः अहं त्वकामस्त्वद्भक्तस्त्वं च स्वाम्यनपाश्रयः ज्ञान्यतेह वयोरर्थो राजसेवकयोरिव यदिराशिषते कामान् भ्रांस्त्वं भरतर्षभ कामानां यद्य संग्रोहं भवतस्तु वृणेवरम् इन्द्रियाणि मनः प्राण आत्मा धर्मोऽधिधर्मति श्रीस्तेजः स्मृति सत्यं यश्च नश्यन्ति जन्मना विमुञ्चति यदा कामान् मानवो मनसि सदां तुरीयः पुण्डरीकाक्ष भगवत्वाय कल्पते नमो भगवते तभ्यं पुरुषाय महात्मने हरेद्भुतसिंहाय ब्रह्मणे परमात्मने नृसिंहवाच नैकान्तिनो मे मयि जात्वः आशासते मत्र च ये भवद्विदा अथापि मन्वन्तरमेतदत्र दैत्येश्वराणामनुवंशभोगान् कथामधीया जषमाणप्रियास्तमावेश्य मामात्मनि सन्तुमेकं सर्वेषु भूतेष्वधियज्ञमीशं यजस्य योगेन च कर्महिन्वन् भोगेन पुण्यं कुशलेन पापं कलेवरं कालजपेन हित्वा कीर्तिं विशुद्धां श्रीलोकगीतां वितामामे शशिमुक्तबन्धः य एतत्कीर्तयेन्मह्यं त्वया गीतमिदं नरः त्वं च मां च स्मरन् काले कर्मबन्धान् प्रमुच्यते श्रीप्रह्लादवाच वरं वरे एतत्ते परदेशान् महेश्वर यदनन्दत्पता मे त्वामवद्यास्ते चेश्वरं विद्वामर्शाशय साक्षात् सर्वलोकगुरुं प्रभुन् भ्रातृहेति मृषादृष्टिस्तद्भक्ते मयि चागवान् तस्मात् पता मे पूयेत दुरान्तद्दुस्तरादघात् पूतस्ते पाङ्गसन्दृष्टस्तदा कृपणवत्सल श्रीभगवानवाच त्रिसप्तभिः पिता पूत पितृभिः गा यत्साधुष्य कुले जातो भवान् वैकुलपावनः यत्र यत्र च मधुभक्ता प्रशान्ता समदर्शिनः साधवः सदुचारास्ते पूयान्त्यपिकीकटा सर्वात्मनान् हिंसन्ति भूतग्रामेषु किञ्चन उच्चापचषु दैत्येन्द्र मद्भावेन गतस्पृहा भवन्ति पुरुषालोके मद्भक्तास्त्वामनुव्रताः भवान् मे खलु भक्तानां सर्वेषां प्रतिरूपधे कुरुत्वं प्रेतकार्याणि पितुः भूतस्य सर्वसा मदङ्गस्पर्शनेनाङ्ग लोकान् यास्यति सुप्रजा पितृं च स्थानमातिष्ठ यथोक्तं ब्रह्मवादिभिः मय्यावेश्य मनस्तात् कुरु कर्माणि मत्पररा नारदवाच प्रह्लादोऽपि तथा चक्रे पितर्युत्साम्प्रायिकं यथा भगवान् राजन्नविषक्तो द्विजोत्तमे प्रसादसुमुखं दृष्ट्वा ब्रह्मा नरहरिं हरिं स्तुत्वा वाग्विपवित्रापि प्राह देवादिभिर्वृतः ब्रह्मोवाच देवदेवाखिलाध्यक्ष भूतभावनपूर्वजादिष्ट्या तेन तः पापो लोकसन्तापनोऽसुरः यशो लब्धपरोमत्तो न बध्योपमदश्रिभिः तपयोगबलोन्नद्ध समस्तनिगमानः दिष्ट्याश्यतनयः साधुर्महाभागवतोर्वगा त्वया विमोचतो मृत्यो दृष्ट्वा तां समितोर्धना एतद्वपुस्ते भगवान् ध्यायत प्रेतात्मना सर्वतो गोप्तिसन्त्रास्यान् मृत्योरभिजगान् सदा नृसिंह उवाचमेवं वरो सुराणां त प्रदेह्य पद्मसंभवाबरः कुरूरनिर्हादनसर्गाणां महीनाममृतं तदः नारदवाच इत्युक्त्वा भगवान् राजंस्तत्रैवान्तर्तति हरियदृश्यसरभूतानां पूजितः परमेश्वरः ततः सम्पूज्य सरसा भवन्दे परमेश्वरं भवं प्रजापतीन् देवान् प्रह्लादो भगवत्कला ततः काव्यादिभिः सार्धं मुनिभिः कमलासनः दैत्यानां दानवानां च प्रह्लादमकरोत्पत्तिं प्रतिनन्द्य ततो देवा प्रयुज्य परमाशुषा स्वधामानि युवराजं ब्रह्मद्या प्रतिपूजितः एवं तौ पार्षदो विष्णु भर्तृत्वं प्रापितो ते हृदयस्थितेन हरिणाभैरभावेन तौ हतो पुनश्च विप्रसापेन राजस्व राक्षसौ तौ बहुवतोपमकर्णदशग्रीवो हतौ तौ रामविक्रमे शयानो यदि निर्विन्न हृदयो रामसायके तच्चत्रौ दुर्देहं यथा प्राक्तनजन्मनि तविहात पुनर्जातौ शिशुपालकरुषुजौ हरोर्वैरानुबन्धेन पश्यतस्ते समीयतु येनः पूर्वगतं तत् यत्तद्राजान कृष्णवैर्न जयस्तुन्दे तदात्मानः कीटवेशस् यथा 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 भगवतो भक्त्या परमया विदा निपाश्यद्यादयसाम्यसात्म्यं हरेस्तच्चिन्तयायुः आख्यातं सर्वमेतत् यन्मां त्वं परिविष्टवान् तमघोषदादीनां हरे स्वात्ममपि द्विषाम् एषा ब्रह्मण्यदेवस्य कृष्णस्य च महात्मनः अवतारकथापुण्या वधो यत्रादिदत्यः प्रह्लादस्यानुचरितं महाभागवतस्य च भक्तिर्ज्ञानं विरक्तस्य याथात्म्यं च वै हरे सर्गस्तत्यप्येषस्य गुणकर्मानुवर्णनं परापरेषां स्थानानां काले नैयव्यत्ययो महान् धर्मो भागवतानां च भगवान्येन गम्यते आख्याने यस्मिन् समाम्नातम् आध्यात्मकमशेषतः य एतत्पुण्यमाख्यानं विष्णोर्वीर्योपबृंहतं कीर्तये श्रद्धया श्रुत्वा कर्मपाशैर्विमुच्यते एतद्यादिपुरुषस्य मृगेन्द्रलीलां दैत्येन्द्रयूथपदं प्रेतप्रवेदितः दैत्यात्मजस्य शतां प्रपृश्य पुण्यं श्रुत्वा न भावमकुतो भयमेति लोकं यूयं न लोके वदभूरिभागा लोकं पुराणामुर्योभियन्ति येषां ग्रहाणा वसतीति साक्षात् गूढं परं ब्रह्म मनुष्यलिङ्गं स वा अयं ब्रह्म महद्ब्रह्मज्ञ कैवल्यनिर्वाणसुखानुभूति प्रियश्रेयतुभा खलु मातुलेय आत्मारणीयो बधिकृद्गुरुश्च नयश्च
यस्य साक्षात् भगवद्मजादिभिः रूपं धियापस्ततयोपवर्णितं मौनेन भक्त्योपशमेन पूजिता प्रसीदता मे ससात्वतां प्रति स एष भगवान् राजन् व्यतनोद्व्यतं यश पुरारुद्रश्च देवश्च मयेनानन्तमायिना राजोवाच कस्मिन् कर्मणि देवश्च मयो यञ्जगदीशतो यथा चोपतिता कीर्ति कृष्णेनानेन कथ्यतां नारदोवाच नृजदा असुरादेविर्युध्येनेनोपबृङ्गते मायनां परमाचार्यम् अयं शरणमायुः स निर्माय पुरस्त्रस्तो हेमीरोप्यायसिर्विभो दुर्लक्ष्यापाय संयोगया दुर्वितर्क्यपरिच्छदा ताभिस्ते सुरसेनान्यो लोका श्रीनसेश्वरान् नृप स्मरन्तो नाशयाश्चक्रु पूर्ववैरमलक्षता ततस्तेनेश्वरा लोका उपासाद्यश्वरं विभो त्राहीनस्तावकान् देवा विनष्टास्त्रीपुरालये अथानुगृह्य भगवान् मा वेष्टेधीसुरान् विभूतशरं धनुषि सन्ध्याय पुरुषस्त्रं प्रमुञ्चत ततोऽग्निवर्णा एषव उत्पेतु सूर्यमण्डलात् यथा मयूखसन्दोहा नादृश्यन्त पुरो यतः तैः सृष्ट्वा विषवस्रवे निपेतु स्म प्रोवकसा नानातानानीय महायोगी मह्यः कूपरसेक्षपत् श्रद्धामृतसरभ्रष्टा वज्रसारामहोजसा उत्तस्तुर्मेघदलना वैद्युता उपवीभया विलोक्य भग्नसङ्कल्पं विवनस्कं वृषध्वजं तदायं भगवान् विष्णुस्तत्रोपायमकल्पयत् वत्स आसीत् तदा ब्रह्मा स्वयं विष्णुरयं हि गौ प्रविश्य त्रिपुरं काले रसकूपामृतं पबौ ते सुरायोऽपि पश्यन्तो नन्यषेदुन्विमोहिता तद्विज्ञाय महायोगी रसबालानितं जगो स्वयं विशोकाशोकार्तान् स्मरन् दैवगतं च तां देवोऽसुरो नरोऽन्यावानेश्वरोऽस्तिह कश्चन आत्मनोऽन्यश्वादिष्टं दैवेनापोहितं द्वयोथासो शक्तिभिश्वाभिषक्तो शम्भो प्राधानकं यथा धर्मज्ञानपरित्योद्धृ तपो विद्याक्रियादिभिरथं सूतं ध्वजं वाहन् धनुर्वर्मशरादि सन्नद्धो रथमास्थाय शरं धनुरुपाददे शरं धनुषि सन्ध्याय मुहूर्ते अभिजितिरीश्वरः ददाह तेन दुर्वेद्य हरोथ त्रिपुरो नृप दिविदन्दभयोनेतरविमानशतसङ्कुला देवर्षिपितृसद्ये सा जयति कुसुमोत्करै अवाकरञ्जगनिर्दिष्टा ननतश्चाप्सरोगणा एवं दुग्धा पुरस्पृष्ट भगवान् पुरः नृपा ब्रह्मादिभिः स्तूयमानः स्वधाम प्रत्यपद्यत एवं विधान्यश्च हरिस्वमाया विडम्बमानश्च निलोकमात्मना वीर्याणि गीतान् ऋषभिर्जगद्गुरो लोकान् पुरान्यान्य परं वदामि किं जय श्रीमद्भागवते महापुराणे पारमहंस्यासंहितायां सप्तमस्कन्धे युधिष्ठिरनारदसंवादे त्रिपुरविजयो नाम दशमोऽध्यायः श्रीराधाकृष्णचरणार्पणमस्तु कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो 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 भगवते वासुदेवाय एकादशोऽध्यायः श्रीशुकवाच श्रुत्वेहितं साधुसवासवाजितं महत्तमाकर्ण्य रुक्रमात्मनि युधिष्ठिरो दैत्यपतिर्मदायुधः पप्रच्छ भूयस्तनयं स्वयं युधिष्ठिरोवाच भगवत्स्रोतमिच्छामि नृणां धर्मसनातनं वर्णाश्रमचारवतं यत्पमान् वन्दते परं भगवन् प्रजापते साक्षादात्मज परमेश्वरः सदानां सम्मदो ब्रह्मस्तपयोगसमाधिभिः नारायणपराभिप्राधर्मं गुह्यं परं विदु करुणासाधुः शान्तस्तद्विधान तथा परे नारदवाच नत्वा भगवतेजाय लोकानां धर्महेतवे भक्षे सनातनं धर्मं नारायणमुखाश्रितं योऽवतीर्यात्मनोंशेन दाक्षायण्यां तु धर्मतः लोकानां सुस्थयेधास्ते तपो बद्रिकाश्रमे धर्ममूलं हि भगवान् सर्वदेवेदमयो हरि स्मृतं च तद्वदाराजन्यन्येन चात्मा प्रसीदति सत्यं दया तपस्वचं तितिक्षेक्षा समोदमः अहिंसा ब्रह्मचर्यं च त्यागः सन्तोषस्वाध्याय आर्जवं सन्तोषसमदृक्सेवा ग्राम्येहो परमसनेधृणां विपर्ययेक्षयः मौनम् आत्मविमर्शनम् अन्याद्यादे संविभागो भूतेभ्यश्च यथार्हता ते आत्मदेवता बुद्धि सुतरां नृषभाण्डव श्रवणं कीर्तनं चास्य स्मरणं महतां गते सेवेज्यावन निर्दास्यं सख्यमात्मसमर्पणं नृणामयं परोधर्मो सर्वेषां समुदारत त्रिंशलक्षणवान् राजन् सर्वात्मा येन तुष्यति संस्कारा यदि वच्छन्न सद्विजो जगाद्यमः जगादीयम यज्ञा अध्ययनदानानि भेतानि तु जन्मनां जन्मकर्मावदातानां क्रियाश्चाश्रमचोदिताः विप्रस्याध्ययनादीनि षडन्यस्य प्रतिग्रह राज्ञो वृत्तिः प्रजागोप्तरविप्राद्वाकरादिभिः वैश्यस्तु वार्ता वृत्तिश्च नित्यं ब्रह्मकुलानुगा शूद्रस्य तु शुश्रूषा वृत्तिश्च स्वामिनो भवेत् वार्ता विचित्रशालीन यायावरशलोचनं विप्रवृत्तिश्चतुर्धेयं श्रेयसी चोत्तरोत्तरा जगन्योनोत्तमां वृत्तिमनापदि भजेन्नरः ऋतेराजन्यमापत्सु सर्वेषामपि सर्वशः ऋतामृताभ्यां जीवेत मृतेन वा सत्यानताभ्यां जीवेत न स्वभृत्या कथञ्चन ऋतमच्छं शलप्रोक्तम् अमृतं यदयाचतं मृतं तु नित्याञ्च स्यात् ममृतं कर्षणस्मृतं सत्यानृतं तु वाणिज्यं स्ववृत्तिर्नीच सेवनं वर्जयेत्तां सदापि पुरो राजन्यस्य जुगुप्सतां सर्ववेदमयो विप्र सर्वदेवमयो नृपः समोदमस्तपस्वचं सन्तोषक्षान्तिरार्जवं ज्ञानं दयाच्यतात्मस्त्वं सत्यं च ब्रह्मलक्षणं शौर्यं वीर्यं धृतिस्तेजस्त्यागः आत्मजय क्षमा ब्रह्मण्यता प्रसादश्च रक्षा च क्षत्ररक्षणं देवगुरुभिश्च देवभक्तिस्त्रिवर्गपरिपोषणम् आस्तिक्यमध्यमो नित्यं न्यपणं वैश्यलक्षणं शूद्रस्य सन्निधि शौचं सेवा स्वामन्यमायया अमन्त्रयज्ञस्तेयं सत्यं गोविप्ररक्षणं स्त्रीणां च पतिदेवानां तत्शुश्रूषानुकूलता तद्बन्धुष्वनुतीर्थश्च नित्यं तद्व्रतधारणं सम्मार्जनोपलेपाभ्यां गृहमण्डलवर्तनै
स्वयं च मुण्डता नित्यं परिमृष्टपरिच्छदा कामेरुच्चावचै साध्वी प्रश्रयेण दमेन च वाक्ये सत्ये प्रिये प्रेम्णा काले काले भजेत्पदिं सन्तुष्ट्या सन्तुष्टालोरुपारक्षा धर्मज्ञा प्रियसत्यवाक् अप्रमत्ता शुचि स्निग्धा पतिं त्वपतितं भजेत् या पतिं हरिभावेन भवेत् श्रीरपतत्परा हर्यात्मना हरेलोकपत्या श्रीरपमोदते वृत्तिसङ्करजातीनां तत्त्वत्कुलगता भवेत् अचौराणां पवापानामन्त्यजानेव सायिनां प्रायस्वभावे तो नृणां धर्मो युगे युगे वेदऋग्भिस्मतो राजन् प्रीत्य चेतसर्मकृत् वृत्त्या स्वभावकृत्या वर्तमानस्वकर्मकृत् हित्वा स्वभावजं कर्म शनैः निर्गुणतां यात् उपाप्यमानं क्षेत्रं स्वयं निर्वीर्यतां यात् न कल्पते पुनः सूत्ये उक्तं बीजं न दश्यति एवं कामाश्रयं वित्तं कामानामतिसेवया विरज्येत तथा राजन्नाग्निपत्कामबिन्दुभिः यस्य लक्षणं प्रोक्तं पुंसो वर्णपरव्यञ्जकं यदन्यत्रापि दृश्येत तत्तेनैव विनिर्दिशे श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तमस्कन्धे युधिष्ठिरनारसंवादे सदाचारनिर्णयो नाम एकादशोऽध्यायः। श्रीराधाकृष्णचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। ओं नमो भगवते वासुदेवाय। अवतारो हरेर्योऽयं कीर्तयेदन्वहं नरः संकल्पास्तस्य सिद्ध्यन्ति स याति परमां गतिम्। अथ द्वादशोऽध्याय। नारदोवाच ब्रह्मचारी गुरुकुले वसन्तान्तो गुरोर्गतम् आचरान्दासवन्वी च गुरौ सदृढसौहृद सायं प्रातरपासीत गुर्वन्यर्गसुरोत्तमात् उभे सन्ध्ये च यद्वाक् जपन् ब्रह्म समाहितः छन्द्यान् सधीयेत गुरो राहुतश्चेतस्वेन्द्रतः उपक्रमे वसाने च चरणो शिरसा नमेत्। मेखलाजनवासांसि जटादण्डकमण्डलोन् बिभ्रियादुपवीतं च दर्भपाणिर्यथोदितं सायं प्रातः श्रेद्वेक्षं गुरुवे तन्निवेदयेत् भञ्जीत यद्यनुज्ञातो नो चेदुपवसेत् क्वचेत् सुशीलोमितभक्दक्ष श्रद्धानो जितेन्द्रियः यावदर्थं व्यवहरेत् स्त्रीषु स्त्रीनिर्जितेषु च व्रजेत् प्रमदागाथाम् अगृहस्थो बृहद्व्रत इन्द्रियाणि प्रमाथीनि हरन्त्यपि यतेर्मनः केशप्रसादनोन्मर्दस्नपनाभ्यजनादगां गुरुस्त्रीभिर्युवतिभिः कारयेन्नात्मनो युवान्नन्वग्निः प्रमदानाम घृतकुम्भसमपमान् सुतामपि रहोजयुहादन्यदा यावदर्थकृत् कल्पयत्वात्मना यावादाभासमिदमीश्वरः द्वैतं तावन्न भ्रमेत ततो यस्य विपर्ययः। एतत्सर्वं गृहस्थस्य समां नाथं यतेरपि गुरुवृत्तिर्विकल्पेन गृहस्थस्तर्तुगामिनः अञ्जनाभ्यञ्जनोन्मर्दस्त्रवलेखामशं मधु स्रग्गन्ध लेपालङ्कारस्त्यजेद्युर्येतव्रताः उषत्वेवं गुरुकुले द्विजोधित्यावपद्य च त्रयीं साङ्गोपनिषदं यावदर्थं यथाबलं दत्त्वा परमनज्ञातो गुरोः कामं यदीश्वरः गृहं वनं वा प्रविशेत् प्रव्रजेत तत्र वा वसेत् अग्नौ गुरवात्मने च सर्वभूतेष्वदोक्षजां भूतेष्वधामविपश्येत् प्रविष्टं प्रविष्टवात् एवं यतो ब्रह्मचारी बाणप्रस्थो यतिर्गृही चरन्वेदितविज्ञानः परं ब्रह्मादिगच्छति बाणप्रस्थस्य वक्ष्यामि नियमान् मुनिसम्मतान् यानादिष्टन् मुनिर्गच्छत् दृश्ये लोकमिहाञ्जसा न कृष्टपच्चमश्नीयादकृष्टं चापि कालतः अग्निपक्वमनादमथामं वा अर्कपक्वमता हरेत् वन्येश्वरप्रोढासा निर्वपेतकालचोदितान् लब्धेन वेन वेन्नाद्ये पुराणं तु प्रत्यजेत् अग्न्यर्थमेव शरणमटजं वादृकन्दरां श्रयेत हिमवायुग्निर्वर्षाकातमषाट् स्वयं केशरो मनखस्मश्रो मलाने जटलो दधत् कमण्डुल्वजनेदण्ड बल्कलाग्निपरिच्छदाञ्चरेद्वने द्वादशब्दान् अष्टौ वा चतुरो मुनिः द्वावेकं वा यथावद्भिर्न विपद्येते कर्चतुः यदा कल्पस्वक्रियायां व्याधि विरजराथवा आनुक्चक्याम विद्यायां कुर्यादनशनादिकम् आत्मन्यग्निं समारोप्य सन्न्यस्याहं ममात्मकां कारणेषु निषेत् सम्यक् संघातं तु यथारका खोद्या खेखानि वायो निःश्वासंस्तेजस्युष्माणमात्मान् अप्स्वश्रिक्श्लेष्णभूयानि क्षतो येषं यथोद्भवं वाचमग्नौ सवक्तव्यामिन्द्रे शल्पं करावे वदानि गत्यपयसीरत्योपस्थं प्रजापदौ मृत्योपायं विसर्गं च यथा स्थानं विनिर्दिशे दिक्षु श्रोतं सनादेन स्पर्शमध्यात्मनि त्वचं रूपाणि चक्षुषाराजन् ज्योतिष्याभिनिवेशयेत् अप्सुपचेतसाजव्यां गृहैर्घ्राणं चतो नशेत् मनोरथे चन्द्रे बुद्धिं बुद्धि कपवरो कर्माण्यध्यात्मना रुद्रे यदहं ममता क्रिया स्वत्तेन चत्रं क्षेत्रज्ञे गुणैर्वैकारकं परे अप्सोक्षतिमभोर्योतिष्यतो वायो नवस्वयं कूटस्थे तच्चमहति तदव्यक्तेक्षरे च तत् इत्यक्षरतयात्मानं जन्मात्रमविशेषतं ज्ञात्वा द्वयोत विरमेद दग्धयोनिर्वाणलः। जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां यः सप्तमस्कन्धे युधिष्ठिरनारसंवादे सदाचारनिर्णयो नाम द्वादशोऽध्यायः। श्रीराधाकृष्णचरणार्पणमस्तु।
कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। ओं नमो भगवते वासुदेवाय। अवतारो हरेर्योऽयं कीर्तयेदन्वहं नरः संकल्पास्तस्य सिद्ध्यन्ति स याति परमां गतिम्। अथ त्रयोदशोऽध्याय। नारदवाच कल्पस्त्वेवं परिव्रज्य देहमात्राविशेषतः ग्रामेकरात्रविधिना निरपेक्षश्चरेन्महीं बिभ्रियात् यद्य सोवास कोऽपि नाच्छादनं परं त्यक्तं न दण्डलिङ्गादिरन्यत् किञ्चनापदि एक एव चरेद्भिक्षरात्मा रामो पुनवासः सर्वभूतश्रान्तो नारायणपरायणः पश्येदात्मन्यतो विश्वं परे ससतोऽव्यये आत्मानं च परं ब्रह्म सर्वत्र सदसन्मये सप्तप्रबोधय सन्ध्यावात्मनो गतिमात्मृतेक् पश्यबन्धं च मोक्षं च मायामात्रं नमस्ततः नाभिनन्द्ये ध्रुवं मृत्युमध्रुवं वा जीवितं कालं परं प्रतीक्षेत भूतानां प्रभवाप्यं नासत्शास्त्रेषु सज्जेत नोपजीवेत जीविकाम् बाधाबाधास्तेत्रकान् भक्षं कञ्चन संश्रयेत् न शिष्यान् न बध्नीत ग्रन्थान् नैवाभ्यसेत् बहून् न व्याख्यामुपयुञ्जीत नारभ्यानारभेत् क्वचेत् न यतेराश्रमप्रायो धर्महेतुर्महात्मनः शान्तस्य समचित्तस्य बिभ्रियादतवा त्यजेत् अव्यक्तलिङ्गो व्यक्तार्थो मनिष्यन्मत्तवारवत् कविर्मूकवदात्मानं सदृष्ट्वा दर्शेन्द्रणाम् अत्राप्यदाहरन्तीमम् इतिहासं पुरातनं प्रह्लादस्य संवादं मुनिराजगरस्य च तं शयानं धरोपस्थे कावेर्यां संयुसानुनि रजस्वलेस्तन्नूर्देशेर्निगूढा मलतेजसं ददर्श लोकान् विचरन् लोकतत्त्वविषयाव्रतमात्ये कतिपय प्रह्लादो भगवत्प्रियः करुणाकृतिप्रवाच लिङ्गे वर्णाश्रमादिवी न विदन्ति जनायम्बे योऽसाविति न वेति च तम नत्वाभ्यर्च विधिवत्पादयो शिरसा स्पृशन् बिभत्सुरदमाप्राक्षेण महाभागवतोऽसुर विवर्षिकायां पीबानं सोद्यमो भोगवान्यथा वृत्तं च बोध्यमवतां भोगो वृत्तवतामिह भोगिनां खलु देहोऽयं पीबा भवति नान्यथा न तेषयानश्च निरुद्यमश्च ब्रह्मण्यर्थो यदय भोग अभोगिनोऽयं तविप्रयेह पीबा यदस्त्वद्वदनक्षमं चेत् कविकल्पो निपुणदृक्चित्रप्रियकथसमालोकस्य कुरुदकर्म शेषे तद्भिक्षतापि वा नारदवाच साहित्यं दैत्यवदना परिपृष्टमहामुनि स्मयमानस्तमभ्याः तद्वाकमृत्यन्त्र ब्राह्मणवाच वेदेदमसुरश्रेष्ठ भवान् नन्वारसत्तमः ईहो परमयो नृणां पदान्यध्यात्मचक्षुषा यश्च नारायणो देवो भगवन् यद्गतः सदा भक्त्या केवलयाज्ञानं धुनोति ध्वान्तमर्कवत् अथापि ब्रूमहे प्रश्नास्तव राजन्यथा श्रुतं सम्भावनीयो हि भगवान् आत्मनः शुद्धिमच्छतां तूष्णया भगवाहिन्या योग्ये कामैरपूरया कर्माणि कार्यमाणोऽयं नानायोनिषयोजितः यदृच्छया लोकमिमं प्रापितः कर्मभिर्भवन् स्वर्गापवर्गयोर्द्वारं तिरश्चां पुनरस्य च तत्रापि दम्पतीनां च सुखायान्यापनत्यै कर्माणि कुर्वतां दृष्ट्वा निवृत्तोऽस्मि विपर्ययं सुखमस्यात्मनोरूपं सर्वे व्यपरस्तनो मनः संस्पर्शजान् दृष्ट्वा भोगान् स्वप्यामि संवसान् इत्येतदात्मनः स्वार्थं सन्तं विस्मृत्य वैपमान् विचित्रामसदिद्वैते घोरामाप्नोति संस्कृतिं जलं तद्वद्भवेश्चन्नं हित्वा ज्ञोजलकाम्या मृगतृष्णा बाधावेत् यथान्यत्रार्थदृक्स्वतः देहादिभिर्देवतन्त्रैरात्मनः सुखमीहत दुःखात्यं जानिशस्य क्रियामोघा कृता आध्यात्मकादिभिर्दुःखैरविमुक्तस्य करचेन्मर्त्यस्य कृच्छोपनतेरर्थे कामे क्रियते किं पश्यामि नाम क्लेशां लब्धा नाम च तात्मनां भयादलब्धर्नद्राणां सर्वतोऽभिशङ्किनां राजतश्चोव्रतः शत्रुः स्वजनात्मस्वपक्षतः आर्थिभ्यः कालतः स्वमान् नित्यं प्राणार्थपद्भ्यं शोकमोहभयक्रोध रागक्लेभ्यसनादिः जन्मूलास्य नृणां जव्या स्पृहं प्राणार्थयोर्बुधः मधुकार महासर्प लोकेस्मिन्नो गुरुत्तमो वैराग्यं प्रदोषं च प्राप्ता यच्छक्ष्यावयं विराग सर्वकामेभ्यो शिक्षतो मे मधुव्रतात् कच्छाप्तं मधुवद्वत्तं हत्वाप्यन्यो हेत्पतिम् अनीह परिदुष्टात्मा यदृच्छोपनतादहं नो चिच्छे वरद्वानि महाहिर्वसत्वान् क्वचिदल्पं क्वचिद्भूरि वञ्चेन्नं स्वादु साधु वा क्वचिद्भूरि गुणोपेतं गुणहीनवतः क्वचित् श्रद्धयोपरतं क्वापि कदाचन्मानवर्जितं पुण्यव्यक्त्वात् कस्मिंश्चन दिवानक्तं यदृच्छया क्षमं दुकुलमजनं चीरं मल्कलमेव वा वश्यन्यदपि सम्प्राप्तं दृष्टभुक्तष्टधीरहम् क्वचिच्छयधरोपस्थे तृणपर्णास्मभस्मसु क्वचित् प्रासादपर्यङ्के कशुपो वा परीक्षया क्वचित् स्नातो न लिप्ताङ्ग स्ववासाश्रव्यलङ्कृत रथे वा श्वेशरे क्वापि दिग्वासाग्रहवद्बुभो नाहं नन्दे न च स्तोमि स्वभावविषमं जनम् एतेषां श्री आशास्ते यथैकात्म्यमहात्मनि विकल्पं जुह्याच्चत्तो तामनश्यर्थविभ्रमे मनोवैकारके हत्वा तन्मायां जुहोत्तिनो आत्मानुभूतो तां मायां जुह्यात् सत्यदृङ्मणि ततो निरीहो भ्रमेत स्वानुभूत्यात्मनिस्ततः स्वात्मवृत्तं मयेत्थं ते सुगुप्तमविवर्णतं व्यपेतं लोकशास्त्राभ्यां भगवान् हि भगवत्परः नारदवाच धर्मं पारमहंसं वे मुने श्रुत्वा सुरेश्वरः पूजयित्वा तदा प्रीत आमन्त्र्य प्रयोगृहं जय श्रीमद्भागवते महापुराणे पारमहंसां संहितायां सप्तमस्कन्धे युधिष्ठिरनारदसंवादे यतिधर्मे त्रयोदशोऽध्यायः श्रीराधाकृष्णचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। ओं नमो भगवते वासुदेवाय।
अवतारो हरेर्योऽयं कीर्तयेदन्वहं नरः संकल्पास्तस्य सद्यन्ति स याति परमां गतिम्। अथ चतुर्दशोऽध्यायः दुष्टवाच गृहस्थ एतां पदवीं विधिना येन चाञ्जसा याति देवऋषे ब्रूहि मातृशो गृहमूढधि नारद उवाच गृहस्वस्थो राजन् क्रिया कुर्वन् गृहो च ता वासुदेवार्पणं साक्षात् वासीद महामुनीन् शृण्वन् भगवतो वीक्षणम् अवतारकथामृतां श्रद्ददानो यथा कालम् उपशान्तजनावृतुः सत्सङ्गासनकेसङ्गम् आत्मजायात्मजादिषु विमुच्येन्मुच्यमानेषु स्वयं स्वप्नवदत्तता यावदर्थमुपासीनो देहे गेहे च पंडितः विरक्तो रक्तवत्तत्र निलोके नरतान्यसेत् ज्ञातः पितरोपुत्रा भ्रातरयश्रद्धो परे यद्वदन्ति यदिच्छन्ति नानो चानुमोदेत निर्ममः दिव्यं भौमं चान्तरिक्षं वित्तम् अच्युतनिर्मितम् तत्सर्वं एतत् कुर्यात् बुधः यावत् ब्रियते जठरं तावत् स्वस्थं हि देहिनाम् आदिकं यो विमन्येत स्वस्तेनो दण्डमर्हति मृगोष्ठखरमर्काखो सरीसृप्खगमक्षकाः आत्मनः वृत्रवत् पश्येतेरेषामन्तरं गृहत्रवर्गं नाथ गच्छेन भजेत गृहमित्यपि यथादेशं यथा कालं यावत् देवोपवादितम् आश्वयाघान्देवशायिभ्यः कामान् संविभजेति यथा अप्येकात्मात्मनोदारं ऋणां स्वस्थग्रहो यथा जुहादिदर्थे स्वप्राणा हन्याद्वापतरं गुरुं तस्यां स्वत्वं स्त्रियां जैव्याद्यस्तेन जितो जतः कृमिभिडभस्मनिष्ठान्तं केत्वच्छं कलेवरं क्वत्वदीरतिर्भाया क्वायमात्मानवश्यति सद्धिर्यज्ञावशिष्टार्थे कल्पे यद्वृत्तिमात्मनः शेषस्तन्नं तजन्प्राज्ञ पृथिवीं महतां यात् देवान् ऋषीन्यभूतानि पुत्रिनात्मानमन्वहं स्ववृत्त्यागतवजत्तेन यजितपुरुषं पृथक् विग्रहात्मनोऽधिकाराद्य सर्वास्वर्यज्ञसप्तवं सम्पदः वैतानिकेन विधिना अग्निहोत्रादिना यजेत् नियग्निमुखतोऽयं मे भगवान् सर्वयज्ञभोगज्येत विसाराजन् यथा विप्रमुखे हुतैः तस्मात् ब्राह्मणदेवेषु मर्त्यादिषु यथारथः तेस्ते कामिरजस्विनं क्षेत्रज्ञं ब्राह्मणाननुः कुर्यादापरभक्षीयं मासि पृष्ठपदे द्विजः श्राद्धं पितृ यथावित्तं तद्बन्धूनां च वित्तवान् अयने विष्णवे विषवे कुर्याद्वति पाते दिनक्षये चन्द्रादित्योपरागे च द्वादशी श्रवणेषु च तृतीयायां शुक्लपक्षे नवम्यावत कार्तिके चतुस्रष्टप्यष्टकासु हेमन्ते त्रिशिरे तथा माघे च सप्तम्यां मघाराकासमागमे राकाया चानुमत्या वा मासक्षाणि यतान्यपि द्वादश्यामनुराधास्या श्रवणस्त्रिस्तोत्तरा तिस्रेष्वेकादशी वासो जन्मक्षश्रोणयोगयोग एतिर्षे सहकाला नृणां श्रेयो विवर्धना कुर्यात् सर्वात्मनेतेषु श्रेयोमोघं तदायुषः येषु स्नानं जपो होमो व्रतं देवद्वनार्चनं पितृदेवनवे भूतेभ्यो यद्दत्तं तज्जनस्वरं संस्कारकालो जायाय अपत्यस्यात्मनस्तदा प्रेतसंस्थां मृताहश्च कर्मण्यपदये नृप अत देशान् प्रवक्ष्यामि धर्मादिश्री आभान् सवे पुण्यतमो देश सत्पात्रं यत्र लभ्यते बिम्बं भगवतो यत्र सर्वमेतच्चराचरं यत्र ब्राह्मणकुलं तपो विद्यादयान्वितं यत्र हरेरर्चा सदेश प्रेयसाम्पदं यत्र गङ्गादेवो नद्य पुराणेषु च विस्तृता स्लांसि पुष्करादीनि क्षेत्राण्यर्हाश्रितान्यथा कुरुक्षेत्रं गृहस्रः प्रयागः पुलहाश्रमः नैमिषं फाल्गुनं सेतु प्रभासोत कुशस्थली वाराणसी मधुपुरी पंपा बिन्दुसरस्तथा नारायणाश्रमोनन्दा सीता रामाश्रमादयः सर्वे कुलचलाराजन् महीन्द्रमलयादयः एते पुण्यतमादेश हरेरर्चाश्रिताश्रये एतान् देशान् निषेवेते श्रेयस्कामो यवेक्ष्णसः धर्मो यत्रेतः पुंसां सहस्रादिफलोदयः पात्रं तत्र निरुक्तं मे कविभिः पात्रवित्तमे हरिरेवैक वर्वीश यन्मयं मे चराचरं देवर्ष्वत्सु वेसत्सु तत्र ब्रह्मात्मजादिषु राजन्यदग्रपूजायां मतः पात्रतयाच्युतः जीवराशिवराकीर्ण अण्डकोशङ्कृपो महान् तन्मूलत्वादच्युतेज्य सर्वजीवात्मदर्पणं पुराण्यनेन सृष्ट्वानि नृतर्यकृषदेवता जेते जीवेन रूपेण पुरुषो यशो तेषु भगवाराजन्स्तारतम्येन वर्तते तस्मात् पात्रं हि पुरुषो यावनात्मा यथयते दृष्ट्वा तेषां यथोर्णाम् अवज्ञानात्मनां नृपात्रेतादिषु हरेरच्चा क्रिया एकैः कृता ततोचार्यां हरिंगे च संश्रद्धाय सपर्यापासत वास्तापि नार्थदा पुरुषद्विषं पुरुषस्येऽपि राजेन्द्र स्वपात्रं ब्राह्मणं विदु तपसा विद्यातुश्च दत्ते वेदं हरेस्तनं नन्वश्य ब्राह्मणा राजन् कृष्णस्य जगदात्मनः पुनन्तपात्रसा त्रिलोकीं दैवतं श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तमस्कन्धे सदाचारनिर्णयो नाम चतुर्दशोऽध्यायः। श्रीराधाकृष्णचरणार्पणमस्तु। ओं नमो भगवते वासुदेवाय कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अवतारो हरेर्योऽयं कीर्तयेदन्वहं नरः संकल्पास्तस्य सद्यन्ति स याति परमां गतिम्। अथ पञ्चदशोऽध्यायः। नारदवाच कर्मनिष्ठा दयाके च तपोनिष्ठा नृपापरे स्वाध्यायन्यप्रवचने ये केचित् ज्ञानयोगिनो ज्ञाननिष्ठाय देयानि कव्यान्यातन्यन्मेच्छता देवे च तद्भावे स्यात् अदितेरेभ्यो यथा रथ द्वैदेवे पितृकार्ये त्रीन्
कैकैकमभयत्र वा भोजेत्सु समृद्धोऽपि श्राद्धे कुर्यान्न विस्तरं देशकालो च तश्रद्धा द्रव्यपात्रार्हणानि च सम्यक् भवन्ति नैतानि विस्तरास्वजनार्पणा देशे काले च सम्प्राप्ते अन्यन्यं हरिदैवतं श्रद्धया विधिवत्पात्रे न्यस्तं कामधुकक्षयं देवर्षि पितृभूतेभ्य आत्मने स्वजनाय च अन्नं संविभजन् पश्येत् सर्वं तत्पुरुषात्मकं न तद्यादाम शंसाद्दे न चाद्याद्धर्मतत्त्ववेद मन्यन्येषात् प्राप्तिर्यथा न प्रशंसया नैतादृशः परो धर्मो नृणां सद्धर्ममिच्छतां न्यासो दण्डश्च भूतेषु मनोवाक्यायजश्च च एके कर्ममयान् यज्ञान् ज्ञानिनो यज्ञवत्तमाः आत्मसंयमनेनीह जिह्यति ज्ञानदीपिते द्रव्यज्ञैर्यक्षमाणं दृष्ट्वा भूतानि बिभ्यति एषमा करुणो ह्यन्यादतज्ञो यस्य त्रिभुवं तस्मादेव मन्येन मन्यन्येनापि धर्मभेद सन्तुष्टो हरः कुर्यान्नित्यनैमित्तिकक्रियाः विधर्मपरधर्मश्च आभास उपमाचल अधर्मशाखा पश्चेम धर्मज्ञो धर्मवर्तिजेत धर्मवादो विधर्मस्यात् परधर्मोऽन्यचोदितः अवधर्मस्तु पाखण्डो दम्भो वा शब्दवित्सला यस्तेच्छया कृतापम्भिराभासो याश्रमात् पृथक् स्वभावभेदो धर्मः कस्य ज्येष्ठप्रशान्तये धर्मार्थमपि नेहेत यात्रार्थं बाधनो धनम् अनीहानीहमानस्य महाहेरिविवृत्यतः सन्तुष्टस्य निरीहस्य स्वात्मा रामस्य सुखं कुतस्तत्कामलोभेन धावतोऽर्थेया दिशा सदा सन्तुष्टमनसः सर्वा सुखमया दिशा शर्कराकण्टकादभ्यो यथोपानत्पदशवां संतुष्टकेन वाराजन्न वर्तेरापि वारणा औपस्थ्यजेह्यव्यकार्पण्यान् गृहपालायते जनः असन्तुष्टस्य विप्रवश्य तेजो विद्यातपो यशः स्रवन्तीन्द्रियलौल्येन ज्ञानं चैवावकीर्यते कामस्यान्तं च यच्छत्रुभ्यां क्रोधस्येतत्फलोदयात् जनो याति न लोभस्य जत्वा भक्त्यातिशो भुवः पण्डितावहवो राजन् भोग्या संशयच्छतः सदा सम्पदयोप्येक असन्तोषात् पतन्त्यतः असङ्कल्पा चेत्कामं क्रोधं कामविवर्जनात् अर्थानर्थे क्षयालोभं भयं दत्त्वापमर्शनात् आन्वेक्षक्या शोकमोहो दम्भं महदुपासया योगान्तरायान् मौनेन हिंसां कायाद्यनीहया कृपयाभूतजं दुःखं दैवं जुह्यात् समाधिना आत्मजं योगवीर्येण निद्रां तत्त्वनिषेभया रजस्तमस्य सत्त्वेन सत्त्वं चोपशमेन च एतत्सर्वं गुरोभक्त्या पुरुषो यञ्जसा जयतीश्य साक्षात् भगवती ज्ञानदीपप्रतिगुरो मर्त्या सद्धिश्रुतं तस्य सर्वं कुञ्जरशौचवत् एष वै भगवान् साक्षात् प्रधानपुरुषेश्वरः योगेश्वरेर्विमज्ञाङ्घ्रे लोको यं मन्यते ररं षड्वर्ग संयमेकान्ता सर्वा नियमचोदनः तदन्तायति नो योगानावैह्युस्मावः यथा वार्तादयव्यर्थ योगस्यार्थं न बिभ्रति अनर्थाय भवेयुस्ते पूर्तमिष्टं तथा सतः यश्चित्तविजयेयत्त स्यान्निः सङ्गोपरिग्रह एको विविक्तशरणो भिक्षुर्भिक्षामितासना देशेषु च समे राजन् संस्थाप्यासन आत्मना स्थिरं समं सुखं तस्मिन् आसीतर्जङ्ग ओमिति प्राणापानो सन्निरुद्धात् पूर्वकुम्भकरे च गै यावन्मनस्तजेत् कामान् स्वनासाग्रनिरीक्षणः यतो यतो निरसरति मनः कामतं भ्रमतस्ततः बाहुत्य हृदि निर्वध एवमभ्यसदस्यत्वं कालेनाल्पीसा यदि आनिशं तस्य निर्वाणं यात्य नन्दनवनिवत् कामादिभिरनावद्यं प्रशान्ताखिलवृत्तीय चत्तं ब्रह्मसुखस्पृष्टं नैवोत्तिष्ठेत कर्हि चेत् य प्रव्रज्य गृहात् पूर्वं त्रिवर्गापनात् पुनः यदि सेवेत तान्भिक्षु सवेवान्ताश्च पत्रपः ये स्वदेह स्मृतवनात्मा मर्त्यो विट्किर्विभस्मसात् एनमात्मसात् कृत्वा श्लाघयन्ति सत्तमा गृहस्थस्य क्रियात्यागो व्रतत्यागो बटोरपीतवश्चनो ग्रामसेवा भिक्षुरिन्द्रियलोलता आश्रमापसदायुधे खलवाश्रमपटम्बका देवमाया विमूढास्तानुपेक्षेतानुकम्पया आत्मानं चेदुपजानीयात् परं ज्ञानादताशयः किमेच्छन् कस्य वा हेतुर्देहं पशुनातिलम्पट आहु शरीरं रथमिन्द्रियाणि हयान भीषुन्मन इन्द्रियेषं वर्त्मानि मात्रा दशनां च सूतं सत्त्वं बृहद्बन्धुरमीश्वरष्टम् अक्षं दशप्राणमधर्मधर्मो चक्रेऽभिमानं रथिनं च दीपं धनुर्हितस्य प्रणमं पठन्ति शरं च जीवं परमेव लक्ष्यं रागद्वेषश्च लोभश्च शोकमोहो भयं मद मानवमानसूया च माया हिंसा च मत्सर रजप्रमाद छन्नद्रा शत्रवस्त्वेव मादयः रजस्तमः प्रकृतयः सत्त्वप्रकृतयः क्वचेत् यावन्नृकाय रथमात्मवशोपकल्पं यत्ते गरिष्ठचरणार्चनया निशातं ज्ञानासिमच्युतबलो ददस्तु स्वाराज्यतुष्ट उपशान्त इदं विजयीभात् नो चेत् भ्रमत्तमसदिन्द्रियवाजिसूतानित्योत्पथं विषयदस्य सुनिक्षिपन्ति ते दस्य वसह्यसूतममं तमोन्धे संसारकूप उर्मृत्यभये क्षिपन्ति प्रवृत्तं च निवृत्तं च द्विधं कर्मवेदिकम् आवर्तेत प्रवृत्तेन निवृत्तेश्च निवृत्तेनाश्रते हिंस्रं द्रव्यमयं काम्यम् अग्निहोत्रादिशान्तं दर्शस्य पूर्णमासस्य चातुर्मास्यं प्रशोषतः एतदिष्टं प्रवृत्ताख्यं भूतं प्रवतमेव च पूर्तं सुरालया रामकूपजीव्यादिलक्षणं द्रव्यसूक्ष्मविभागश्च धूमो रात्रिर्वक्षयः अयनं दक्षिणं सोमो दर्श ओषधिविरुधः अन्नं रेत इतिश्चेष पितृयानं पुनर्भव एकैकस्येनानुपूर्व्यां भूत्वा भूत्युः जाते निशैकादशमाशान्ते संस्कारे संस्कृतद्विजे इन्द्रियेषु क्रियायज्ञान् ज्ञानदीपेषु जीवति इन्द्रियाणि मनश्युर्म वाच वैकारकं मनः वाचं वर्णसमाम्नाय
प्राणाय तमंकारेश्वरे नशेत ओंकारं बन्धुनादेतं तं तु प्राणे महत्यमो अग्निसूर्यदवाभ्रान्य शुक्लो राकोत्तरं सुराट् विश्वस्यते सहप्राज्ञस्तुर्य आत्मा समन्वया देव्यानवदं प्राहुर्भूत्वा भूत्वानपूर्वशा आत्मयाज्य शांतात्मा यात्मस्तोन वर्तते एते पत्र देवानाम् अयने वेदे निर्मते शास्त्रेण चक्षुषा वेद जनस्तोऽपि न मह्यति आदावन्ते जनानां सद्बहिरन्तपरावरं ज्ञानं ज्ञेयं यजोवाच्यं तमो ज्योतिस्वयं स्वयम् आवादितोऽपि यावासो यथा वस्तुतया स्मृतः दुर्घटत्वाद् ऐन्द्रियकं तद्वदर्थविकल्पितं क्षित्यादीनां छाया न कथमापि हि दसंघातविकारोऽपि न पृथङ्नान्वितो मृषा धातवो व्ययत्वाच्च तन्मात्रावयवैर्विने न श्रीः सत्यवयविन् वैविन्यसन्नवयवन्ततः स्यासादृशभवस्तावद् विकल्पे सति वस्तुना जागरस्त्वाप यथा स्वप्ने तथा विधिनिषेधता भावाद्वैतं क्रियाद्वैतं द्रव्याद्वैतं तथात्मनः वर्तयन् स्वानुभूत्येह स्त्रीन् स्वप्नान् धनुते मुनि कार्यकारणवस्त्वैक्यमर्शनं पठतन्तुवत् अवस्तुत्वाद्विकल्पस्य भावाद्वैतं तदुच्यते यद्ब्रह्माणि परे साक्षात् सर्वकर्मसमर्पणं मनोवाक्तनवेपार्थं क्रियाद्वैतं तदुच्यते आत्माजाय सदादीनामन्येषां सर्वदेहिनां यत्स्वार्थकामयोरैक्यं द्रव्याद्यतं तदुच्यते यद्यश्यवानि सद्धं स्यात् येन यत्र यतो नृपसतेनेह कर्माणि नरो नान्येरनापदि एतिरन्यस्य वेदोक्तिर्वर्तमानस्वकर्मभिगृहेऽप्यस्य गतं यायाद् राजस्तद्भक्तिभाङ् नरः यथा हि यूयं नरदेवतस्तुजा आपद्गुणादत्तरतात्मनः प्रभो यत्पादपङ्किरसेवया भवानहार्षनिर्जतदिग्गजक्रतोऽहं पुराभवं कश्चित् गन्धर्ववर्णः नाम्नातीति महाकल्पे गन्धर्वाणां सुदत्तमा रूपपेशनमाधुर्य सौगन्ध्यप्रियदर्शनः स्त्रीणां प्रियतमो नित्यं मत्तस्तु प्रलम्बट एकदा देव सत्रेतु गन्धर्वाप्सरसां गुणा उपाहुता विश्वशिग्भिर्हरिगाथोपगायने अहं जगायस्तद्विद्वान् स्त्रीभिः परिवृतो कथः ज्ञात्वा विश्वसयत्तन्मे हेलनं से पुरोजसा याहे त्वं शूद्रतामासो नष्टश्रीकृतहेलन तावद्यास्यामहं यज्ञे तत्रापि ब्रह्मवादिनां शुश्रूषयानुषङ्गेण प्राप्तो यं ब्रह्मपत्रतां धर्मस्ते गृहमेधीये वर्णितपापनाशन गृहस्थो येन पदवी मञ्जसा निशनाम्यां यूयं नृलोके बत भूरिभागा लोकं पुराणा मुनियोऽभियन्ति येषां गृहाणावसतीति साक्षात् गूढं परं ब्रह्म मनुष्यलिङ्गं सवा अयं ब्रह्म महद्ब्रह्मज्ञं कैवल्यनिर्वाणसुखानुभूति प्रियस्वयद्वा खलु मातुलेय आत्मारणीयो विधिकृतगृश्च न यस्य साक्षात् भवपद्मजाद्भिरूपं धियापस्ततवयोपवर्णितं मौनेन भक्त्योपशमेन पूजितः प्रसीदता मेष सदात्वदाम्पति शिशुकवाच इति देवर्षणां प्रोक्तां निशम्य भरतर्षभ पूजयामास सुप्रीत कृष्णं च प्रेमविह्वल कृष्णपार्थ वामन्द्र पूजित प्रयो मुनि श्रुत्वा कृष्णं परं ब्रह्म पार्थः परं विस्मृत इति दाक्षाणीनां ते पृथक् वंशा प्रकीर्तिता देवासुर मनुष्याद्या लोका यत्र चराचरः श्रीमद्भागवते महापुराणे वैयासख्याम् अष्टादशसहस्रायां पारमहंस्यां संहितायां सप्तमस्कन्धे प्रह्लादानुचरिते युधिष्ठिरनारदसंवादे सदाचारनिर्णयो नाम पञ्चदशोऽध्यायः इति सप्तमस्कन्धसमाप्तः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अवतारो हरेर्योऽयं कीर्तयेदन्वहं नर संकल्पास्तस्य सद्यन्ति स याति परमां गतिम्। ओम नमो भगवते वासुदेवाय कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। श्रीमद्भागवत महापुराणम् अष्टमस्कन्ध अथ प्रथमोऽध्यायः। राजोवाच स्वायं भविष्येह गुरो वंशो यं विस्तराच्छ्रुतः यत्र विसृजां सर्गो मनूनन्यान् वदस्विनः यत्र यत्र हरिर्जन्म कर्माणि च महीयस गृह्णन्ति कवयो ब्रह्मास्तानि नो वद शृण्वताम् यद्यस्मिन्नन्तरे ब्रह्मन् भगवान् विश्वभावनः कृतवान् कुरुते कर्ता यतीतेनागतिद्य वा। ऋषिरुवाच मनवस्मिन् व्यतीता षट्कल्पेष्वायं भवादयः आद्यस्ते कथितो यत्र देवादीनां च सम्भव आकुत्यां देवहूत्यां च दोहित्रोस्तस्य वै मनोः धर्मज्ञानोपदेशार्थं भगवान् पुत्रतां गतः कृतं पुरा भगवतः कपिलस्यानुवर्णितम् आख्यास्ये भगवानेज्ञो यच्चकारः कुरुद्वः विरक्तः कामभोगेषु शतरूपापति प्रभो विसृज्य राज्यं तपसे सभार्यो वनमाविशत् सुनन्दायां वर्षशतं पदैकेन भवं स्पृशं तप्यमानस्ततो घोरम् इदमन्वाह भारत। मनुरुवाच येन चेतयते विश्वं विश्वं चेतयतेन यं यो जागर्त्यशयानिस्मिन्नायं तं वेदवेदसः आत्मा भाष्यमिदं विश्वं यत्किञ्चित् जगत्यां जगत् येन त्यक्तेन भञ्जीतामागतः कश्युशुद्धनं यं न पश्यति पश्यन्तं चक्षुरिष्यनिरिष्यतीदं भूतनिलयं देव स्वपर्णामुपधावत नैष्याद्यन्तमध्यं च स्वपरोनान्तरं बहिः विश्वस्यामूनि यदि यस्माद् विश्वं च तद्रुतं महत्स्वविश्वकाय पुरोहित ईश सत्य स्वयं ज्योतिरजः पुराण दत्तेश जन्माद्यजात्मशक्त्या तां विद्व योदस्य निरीहास्ते यथा क्रीडशय कर्माणि हन्ते कर्महेतवे इह मानो हि पुरुषः प्रायो निहां प्रपद्यते इहते भगवानीशो नहि तत्र विसृज्यते आत्मालाभेन पूर्णार्थो नावसीदन्तु येनुतं तमीहमानं निरहङ्कृतं पदं निराशं पूर्णमनन्यचोदितं शिक्षयन्तं निजवर्मसंस्थं प्रभं प्रपद्ये खिलधर्मभावनं
श्रीशुकवाच इति मन्त्रोपनिषदं व्याहरन्तं समाहितं दृष्ट्वा सुरा यातुधान जग्धोमभ्यद्रवंक्षदा तांस्तथा वसदान् वीक्ष यज्ञ सर्वगतो हरियामे परिवृतो देवीर्हत्वा शासत्रपिष्टपं स्वारोचसो द्वितीयस्तु मनुरग्नेः सदो भवाद्यमत्सुषेण सरोचस्मत्प्रमुखास्तस्य चात्मजा तत्रेन्द्रोरोचनस्तस्यास्त्वासे देवा शत्रुशतादयः ऊर्जस्तम्भादयः सप्त ऋषयो ब्रह्मादिना ऋषिषु वेदशरसस्तुषता नाम पत्न्यभूत् तस्यां यज्ञे ततो देवो विभुरत्यभविश्रुतः अष्टाशीतिसहस्राणि मुनयो यदतप्रदा अन्वशिक्षन्मृतं तस्य कौमारब्रह्मचारिणः तृतीयोत्तमो नाम प्रियव्रतसुतो मनः पवनसृञ्जयो यज्ञहोत्राद्यास्तत्सुता नृप वसिष्ठतनया सप्त ऋषयः प्रमदादयः सत्यावेदश्रुता भद्रा देवा इन्द्रस्तु सत्यजेत् धर्मस्य सुनृतायां तु भगवान् पुरुषोत्तमः सत्यसेन ख्यातो जातः सत्यव्रतैः सह सोनृतव्रतदुःशीला न सतो यक्षराक्षसान् भूतद्रुहो भूतगणास्त्वधीति सत्यजित्सका चतुर्थोत्तमभ्राता मरुन्नाम्ना च तामसा व्रतोख्याति नरकेतुरत्याद्यादशतत्वता सत्यकाहरयो वीरा देवास्त्रिशकैश्वरा ज्योतिर्धर्मादयः सप्त ऋषयस्तामसेन्दरे देवाविधृतयो नाम विधृतेस्तनया नृप नष्टाकालेन यैर्वेदा विधृतास्वेन तेजसा तत्रापि यज्ञे भगवान् हरिण्यां हरिमेधसा हरिरत्या रतो येन गजेन्द्रो मोचितो गृहात् राजोवाच बादरायण एतत्ते श्रोतुमिच्छामहे वयं हरिर्यथा गजपतिं ग्राहग्रस्तममुमचत् तत्कथा समहत्पुण्यं धन्यं स्वस्तेन शवं यत्र यत्रोत्तमश्लोको भगवान् गीयते हरि सुतवाच परीक्षतेवं सतुरादरायणे प्रायो प्रविष्टेन कथा सुचोदिता उवाच विप्रा प्रतिनद्य पार्थिवं मदा मुनीनां सदसि स्म शृण्वतां जयश्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् अष्टमस्कन्धे मन्वन्तरानुचरिते प्रथमोऽध्यायः श्रीराधाकृष्णचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। ओम नमो भगवते वासुदेवाय। अथ द्वितीयोऽध्यायः श्रीशुकवा अवतारो हरेर्योऽयं कीर्तयेदन्वहं नरः संकल्पास्तस्य सध्यन्ति स याति परमां गतिम्। अथ द्वितीयोऽध्यायः श्रीशुकवाच आसीद्गिरिवरवजाजन् त्रिकूट इति विश्रुतः क्षीरोदेनावृतः श्रीमान् योजनायतमश्रुतः तावता विस्तृतपर्यत्रिभिशृङ्गे पयोनिधिं दशकं रोचेर्नास्ते रौप्याय शरणमये अन्यश्च कुकुभः सर्वा रत्नधातुविचित्रिते नानाद्रुमलताकुल्मे निर्घोषै निर्जराम्बसां सचावनिज्यमानाङ्घ्रि समन्तात् पयोर्मुभिः करोतु श्यामलां भूमि हरिन्मरकतास्मभिः शुद्धचारण गंधर्व विद्याधर्महोरगै किन्नरीरप्सरोभिश्च क्रीडद्भ्रजिष्टकन्दर यत्र सङ्गीतसन्नादे नदद्गृहममर्षया अभिगर्जन्ति हृदय श्लाघिनः परिशङ्कया नानारण्य पशुभ्रात शङ्कुलद्रोण्यलङ्कृत चित्रद्रुमसरोद्यान कलकण्ठविहङ्गम सरित्सरोभिरच्छोदि कुलिनैर्मणिमालिकै देवश्रीमज्जनामोद सौरभाम्बनिलैर्युत तत्स्यद्रोण्यं भगवतो वरुणस्य महात्मनः उद्यानमृतमन्नाम आक्रीडं श्रेयोषधं सर्वतोऽलङ्कृतं दिव्यनित्यं पुष्पफलद्रुमै मन्दारै पारिजातैश्च पाटलाशोकजम्पकै चूतै प्रियालै पनसैराम्रैरां रातमकैरपि क्रमुकैर्नारिकैरश्च खर्जूरैर्बीजपूरकै मधुकै सारतालैश्च तमालैरसना अर्जुने अरिष्टोदम्बरप्लक्षिर्भटै कंशुकचन्दनै कुचमन्दै कोविदारै सरलै सुरदारभि द्राक्षैक्षरं भाजम्बुभिर्बदर्याक्षाभयामलै बिल्वैकभिद्भिर्जम्भीरै वृतो भल्लातकादिभिः तस्मिन् सरः सुविपुलं लसत्काञ्चनपङ्कजं कुमुदोत्पलगव्यहारो शतपत्रश्रियोर्जितं मत्तषट्पथनिर्गुष्टं सुगन्धैश्च कलश्वनै हंसकारण्यवाकीर्णं चक्राभैसारसैरभि जलकुक्कुटकोयष्टिदात्युः कुलकूजितं मत्स्यगच्छपसञ्चार चलत्पद्मरजपयः कदम्बवेतसनला नीपञ्चलकैव्रतं कुन्दैकुरबुकाशोकै श्रीशैकुटजङ्गुदै कुब्जगैश्वरणयोतिभिर्नागपन्नागजातिभिः मल्लिकाशतभद्रैश्च माधवीजालकादिभिः शोभितं तीरजैश्चान्ये नत्यतरुभिरलं द्रमे तत्रैकदा तद्गिरिकानाश्रयकरुणभिर्वारणयूतपश्चरन् सकण्टकान् कीचकवेणुवेत्रवन् विशालगुल्मं प्रजन्वनस्पतिन् यद्गन्धमात्रा दुर्योगजेन्द्रा व्याघ्रादयोभ्यालमकासकग्रा महोरगाश्चापि भयाद्रवन्ति सगौरकृष्णसर्वाश्वमर्य मृकापराः मैसर्कशल्या गोपुच्छसाला मृगमर्कटाश्च अन्यत्र क्षद्रा अरणाश्वसादयः शरन्दभीता यदनुग्रहेण सकर्मतप्तकर्वीकरेण वे व्रतोमदच्युत् कलभैरनुद्रुता गिरिं गरिम्ना परितप्रकम्पया नशभ्यमाणवलिकुलैर्मदाशनै सरोनिलं पङ्कजरेणुभूषितं जघ्रन् विदूरान् मदविफलेक्षणा व्रता स्वयूथेन दशादितेन तस्वरोपराभ्यासमदागमद्धृतं विगाव्य तस्मिन् मृतामुनर्मलं हेमारबिन्दोत्पलरेणुवासदं पवनकामं नजपस्फुरोद्धमात्मानमद्भिस्नपयन्गतक्लमः स्वपुष्करेण धृतशीघ्रां भुवि निर्पाय संस्म्यान्यपाययत्स्वस्नपयन्यथा गृही वृणीकरेणु कलवांशधर्मदो नाचश्च कृच्छं कृपणोजमाया तं तत्र कश्चिन्नपदेव चोदितो ग्राहो बलीया चरणैरुषा गृही यदृच्छ एवं व्यसनं गतो गजो यथाबलं सोऽधिबलोपचक्रमे यथातरं यूतपतिं करेणव विकृष्यमाणं तरसाबलीयसा विचक्रशोर्धि नधियोपरे गजा पाष्णे ग्रहस्थारेतं न चासकन् नियोध्यतोरैवमिभेन्द्रनक्रयो विकर्षतोऽन्तरतो बहिर्मथ समासहस्रं यगं महीपदे सप्राणयोश्चत्रमभं सदामरा ततो गजेन्द्रस्य मनोबलोजसां कालेन दीर्घेण महानभूद्भ्यः
विकृष्यमाणस्य जले वसितो विपर्यो सकलं जलोकसाहित्यं गजेन्द्रस्य यदापसङ्कटं प्राणस्य देहि विवशयदृच्छया अपारयन्नात्मविमोक्षणे चरं दद्यामां बुद्धिमथाप्यपद्यत न मामिमे ज्ञातरयातुरं मजा कुतः करण्यप्रबन्धिमोचितं ग्राहेण पाशेन विद्यातरावृताप्यहं च तैम्यामि परम्परायणं यगश्चनेशो बलनन्तकोरगात् प्रचण्डवेगादविदावतो प्रशं भीतं प्रपन्नं परिपादयद्भ्यान् मृत्युप्रधावत्यरणं तमिमहि जय श्रीमद्भागवते महापुराणे पारमहंस संहितायाम् अष्टमस्कन्धे मन्वन्तरानुवर्णनं वर्णने गजेन्द्रोपाख्याने द्वितीयोऽध्यायः श्री राधाकृष्णचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अवतारो हरेर्योऽयं कीर्तयेदन्वहं नरः संकल्पास्तस्य सिद्ध्यन्ति स याति परमां गतिम्। ओं नमो भगवते वासुदेवाय। तृतीयोऽध्यायः श्रीशुकवाच एवं व्यवसदोपध्याय समाधाय मनोहृदि जजाप परमं जाप्यं प्राग्जन्मन्यं शिक्षितं। गजेन्द्रोवाच ओं नमो भगवते तस्मै यत् एतच्चदात्मकं पुरुषायादिबीजाय परेशाय विधीमहि यस्मिन्निदं यतश्चेदं येनेदं यदिदं स्वयं योऽस्मात् परस्माच्च परं परस्तं प्रपद्ये स्वयं भवं यस्वात्मनीजं निजमाययार्पितं क्वचिद् विभातं क्वचिदतिरोहितम् आविद्रदिक्साक्षभयं तदीक्षते स आत्ममूलो वतवां परात्परः कालेन पञ्चत्वमृतेषु कृष्णसो लोकेषु पालश्च च सर्वहेतुषु तमस्तदासीत् गहनं गभीरं यस्तस्य पारे विभ्राजते विभो नयश्च देवा ऋषयपदं विदर्जन्तु पुनः घोरतिगन्तुमीरुतं यथा नटस्य कृतिविप्रचिष्टतो दुरत्यानुक्रमणसमावतो दिदिक्षभयश्च पदं सुमङ्गलं विमुक्तसङ्गामनय स्वसाधवः चरन्त्यमोकम् अथवभ्रणं भूतात्मभूता स्वर्दे समय गति नयद्यते चयनुकर्म न नाम रूपे गुणदोषे वा तथा कि लोकाप्यसंभवाय स्वमाय तान्यनुकालमृच्छति तस्मै नमः परेशाय ब्रह्मणे नन्तशक्तये अरूपाय रूपाय नमः आश्चर्यकर्मणे नमः आत्मप्रदीपाय साक्षिणे परमात्मने नमो ग्राम्यदूराय मनश्शीतसाम्भि सत्त्वेन प्रतिलभ्याय नैष्कर्मेण विपश्यता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषाय मूलाय मूलप्रकृतये नमः सर्वेन्द्रियगुणदृष्टे सर्वप्रत्यहेतवे असदाच्छाय योक्ताय सदा भासाय ते नमो नमो नमस्ते खिलकारणाय निष्कारणाय अद्भुतकारणाय सर्वागमाम्नाय महार्णवाय नमोपवर्गाय परायणाय गुणरच्छन्न चतस्मपाय चक्षुविस्फुर्जितमानसाय निष्कर्मभावेन विवर्जितागम स्वयं प्रकाशाय नमस्करोमि मादिक् प्रपन्नपशुपाश विमोक्षणाय मुक्ताय भूरिकरुणाय नमोलयाय स्वांसेन सर्वतनुभिन्मनसि प्रतीत प्रत्यग्दशे भगवते बृहते नमस्ते आत्मात्मजाप्तगृहवृत्तजनेषु शक्तिरस्पाप्रणाय गुणसङ्गविवर्जिताय मुक्तात्मविस्वरदे परिभाविताय ज्ञानात्मने भगवते नम ईश्वराय यं धर्मकामार्थविमुक्तिकामा भजन्त इष्टां गतमाप्नुवन्ति किं त्वाशशूरात्तविमेहमभ्यं करोति मेद ब्रतेऽविमोक्षणम् एकान्तेन यस्य न कञ्चनार्थं वाञ्छन्ति ये वै भगवत्प्रपन्ना अत्यद्भुतं तच्चरितं सुमङ्गलं गायन्त आनन्दसमुद्रमग्ना तमक्षरं ब्रह्मपरम्परेशम् आव्यक्त आध्यात्मिकयोगगम्यं यतीन्द्रियं सूक्ष्मविवाददूरमनन्तमाद्यं परिपूर्णमीडे यस्य ब्रह्मादयो देवा वेदा लोकाश्चराचरा नामरूपविभेदेन फलव्याचकलया कृता यथार्चशोग्ने सवितृगवस्तयो निर्यान्ते संयान्ते सकृत्स्वरोच्च सह तथा यतोऽयं सगुणसम्प्रवाह बुद्धिर्मनखानि शरीरसर्गा सवेन देवा सुरमर्ततिर्यं नष्टीर्न सण्डोनपमानजन्तु नायं गुणकर्म न चन्द्रासन निषेधशेषो जयतादशेषो जिजीविषेमहमिहामया के मन्त्रभयश्चा प्रतिभयोन्य अच्छामि कालेन नैश्च विप्लवस्तस्यात्मलोका वृणश्च मोक्षम् सोऽयं विश्वसजं विश्वम् अविश्वं विश्ववेदशं विश्वात्मानवजं ब्रह्म प्रणतोऽस्मि परमपदं योगग्रन्थत कर्माणो हृदि योगविभावित योगिनो यं प्रपश्यन्ति योगेशं तं नतोऽस्म्यहं नमो नमस्तभ्यमसंयुवेग शक्तित्रयाय अखिलदिगुणाय प्रबन्धबालाय दुरन्तशक्ते गदीन्द्रायण वनवाप्यवर्त्मने नायं वेदस्वमात्मानं यच्छत्ताहन्यतं तं दुरत्यमाहात्म्यं भगवन्तं नतोऽस्म्यहं श्रीशुकवाच एवं गजेन्द्रम् उपवर्णित निर्विशेषं ब्रह्मादयो विविधलिङ्गविदाभिमान नेते यदोपसुशिवन्नखिलात्मकत्वात् तत्राखिलामरमयो हरिराविरासीत् तं तद्वदार्थमुपलभ्य जगन्निवास स्रोत्रं निशम्यद्वय संस्तुवद्भिः छन्दोमयेन गरुडेन समय्यमानः क्षत्रा यदोप्यकं दासो यदो गजेन्द्र सोऽन्तस्वरूपलेन गृहीतार्तो दृष्ट्वा गरत्मति हरिं खपातचक्रम उत्क्षप्य साम्बुजकरं गृहाकृच्छ नारायण किलौरो भगवन्नमस्ते तं वीक्ष पीडितमज सहसावतीर्य सग्रहमासुसरस कृपोज्जहार ग्राहाद्विवाटतमुखादर्णा गजेन्द्रं सम्पश्यतां हरिरमुचतुस्त्रियाणां निज श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् अष्टमस्कन्धे गजेन्द्रमोक्षणे तृतीयोऽध्यायः श्रीराधाकृष्णचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अवतारो हरेर्योऽयं कीर्तयेदन्वहं नर संकल्पास्तस्य सिद्ध्यन्ति स याति परमां गतिम्। ओं नमो भगवते वासुदेवाय।
अथ चतुर्थोऽध्याय श्रीशुकवाच तदा देवर्षिगन्धर्वा ब्रह्मेशानपुरोगमा ममचूकसमासारं संसन्तः कर्मतद्वरे नेतृदन्दभयोदिव्या गन्धर्वान्यत्रजुगुनिशयाशारणासद्दास्तष्टुः पुरुषोत्तमं यशोग्राः सभे सद्य परमाश्चर्यरूपधरे मुक्तो देवलशापेन होर्गन्धर्वसत्त्वमा प्रणम्य सरसादेशम् उत्तमश्लोकमभ्यमयगायते शोधाम कीर्तन्यगुणसत्कथं सोनुकम्पित ईशेन परिक्रम्य प्रणम्य तं लोकस्य पशदो लोकं स्वगामगान्मुक्तकिल्बिष गजेन्द्रभुवत्स्पर्शात् विमुक्तो ज्ञानबन्धनात् प्राप्तो भगवतो रूपं पीतभासा शत्रुभुजा तवै सवै पूर्वभौधराजा पाण्ड्यो द्रविडसत्तमा इन्द्रद्युम्न दिख्यातो विष्णुव्रतपरायणः स एकदा आराधनकालात्मवान् गृहीतमौनव्रतैश्वरं हरिं जटाधरस्तापसाप्लुतोच्युतं सपर्जयामास कुलाचलश्रम यदृच्छया तत्र महायशा मुनिसमागमत्शिष्य गणे परिश्रुत तं वीक्षतूष्णिमगतारणादिकं रेष्यपासीनमर्षस्य कोपः तस्मा इमं शापमदात् साधुरयं दुरात्मा कृतबुद्धिरद्ध विप्रापवन्ता विशदान्तबन्धं यथा गजस्तब्धस्तब्धमती स एव श्रीशुकवाच एवं सप्तागतोऽगस्त्यो भगवान् नृपसानुगा इन्द्रद्युम्नोऽपि राजर्षे दष्टं तदुदारयणापन्नकुरञ्जरिं योनिम् आत्मस्मृतिविनाशिनीं हरिर्जनानुभावेन यद्गजत्वेऽपि न स्मृति एवं विमोक्ष गजयूतपमब्जनाभं स्तेनापि पार्षदगतिं गमितेन युक्तः गन्धर्वसद्दबुधैरुपगीयमानः कर्माद्भुतं सवन् गरुडासनोगात् एतन्महाराज तवेरितो मया कृष्णानुभावो गजराजमोक्षणं स्वर्गं यशस्वं कलिकल्मषापहं दुःस्वप्ननाशं कुरवर्यशृण्वतां यथानुकीर्तयन्ते तत्श्रेयस्कामाद्विजातयः शुचयः प्रातरुत्थाय दुःस्वप्नाद्यपशान्ते इदमाहरे प्रीतो गजेन्द्रं गुरुसत्तमः शृण्वतां सर्वभूतानां सर्वभूतमो विभो श्रीभगवानुवाच ये मां त्वं च सरस्येदं गिरिकन्द्रगाणं वेत्रकीचकवेणुना गुल्मानि स्रपादपान् शृङ्गाणि मानि दक्ष्ण्यानि ब्रह्मणो मे शवस्य च क्षीरोदं मे प्रियं धाम श्वेतदीपं च भासुरं श्रीवत्सं कौस्तभं मालां गदां कौमोदकीं मव स्वदर्शनं पाञ्चजन्यं सवर्णं पतकेश्वरं शेषं च मत्कलां सुष्मा श्रियां देवी मदा श्रियं ब्रह्माणं नारदं शम्भवं प्रह्लादमेव च मत्स्यकूर्मवराहाद्यरवतारे कृतानि मे कर्माण्यनन्तकुर्य पुण्यानि सूर्यं सोमहताशनं प्रणवं सत्यमव्यक्तं गोविप्राणधर्ममभ्यं दाक्षायणी धर्मपत्नी सोमकश्यपयोरपि गङ्गां सरस्वतीं नन्द्यां कालिन्दीं सद्वारणं ध्रुवं ब्रह्मर्षीन् सप्तं पुण्यश्लोकान् समानवान् उत्थायापररात्रान्ते प्रयतासमायतः स्मरन्ति मम रूपाणि उच्यन्ते येन शोकलादीय मां स्तवन्त्यन्येनाङ्गा प्रतिपद्यन्शात्ते तेषां प्राणाते चाहं ददामि बलां मतिं श्रीशुकवाच इत्यादिश्य ऋषिकेश प्रथमाजलोत्तमं हर्षयन् विबुधानीकमारुरुह्य खगादिपं जयश्रीमद्भागवतमहापुराणे पारमहंससंहितायामष्टमस्कन्धगजेन्द्रमोक्षणं नाम चतुर्थोऽध्यायः श्रीराधाकृष्णचरणार्पणमस्तु कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः अवतारो हरेर्योऽयं कीर्तयेदन्वहं नरः संकल्पास्तस्य सद्यन्ति स याति परमां गतिम् ओं नमो भगवते वासुदेवाय पंचमोऽध्यायः श्रीशुकवाच राजन्वितमेतत्य हरिकर्माघनाशनं रजेन्द्रमोक्षणं पुण्यं रेवतं त्वन्तरं शृणु पंचमो रेवतो नाम मनस्तामससोदरः बलिविन्द्यादयस्तस्य सुधार्जनपूर्वका विवृन्दसृगणराजन् भूतरयादय हिरण्यरोमा वेदशुता ऊर्ध्ववार्यादयो द्विजापत्नीविकुण्ठा सुभृश्य वैकुण्ठेश्वरसत्तमे दयो शुकलयाजज्ञो वैकुण्ठो भगवान् स्वयं वैकुण्ठकल्पितो येन लोको लोकनमस्कृतरमया प्रार्थमानेन देव्या तत्प्रियकां या तस्यानुभावगतो गणाश्च प्रमोदया भवमान् ऋणं स्वयं यो विष्णोर्वर्णयेद्वमान् षष्ठश्चक्षपत्र चाक्षसो नाम वै मनोः पुरुषसद्युम्न प्रमुखाश्चाक्षसात्मजा इन्द्रो मन्त्रद्रमस्तत्र देव आप्यादयो गणा मुनेस्तत्र वैराजन् महेश्मद्बीरकादयः तत्रापि देव सम्भूत्यां वैराजस्याभवत् स्वतः अजतो नाम भगवान् अंशेन जगतापति पयोधिं येन निर्मथ्य स्वराणां साधिता सुधा भ्रममाणं सेदृतः कूर्मरूपेण वन्दरः राजोवाच यथा भगवता ब्रह्मन् मथितः क्षीरसागर यदर्थं वां यदश्चाद्रिं दधारां प्रचारात्मनः यथामृतं श्रेयप्राप्तुं किञ्चान्यधवत्ततः एतद्भगवतः कर्म वदस्व परमाद्भुतं त्वया सङ्गत्यमानेन महिम्ना सत्वतां पदे नातितृप्यति मे चित्तं शुचिरं तापतापदं श्रीश्रुतवाच सम्पृष्टो भगवानेवं द्वैपायन सुतद्विजा अभिनन्द्य हरेर्वीर्यम् अभ्याचष्टुं प्रचक्रमे श्रीशुकवाच यदा युद्धेर्श्रेर्देव वाद्यमाना शता युधे गता सबो निपतता नोत्तिष्ठेरन् स्म भूयशः यदा दुर्वास सहसापात् सेन्द्रालोकाश्रयो निवानिश्रिकाश भवस्तत्र नेषुरुज्यादय क्रियाः निशाम्येत सृगणा महेन्द्रवरुणादयः नाद्य गच्छन् स्वयं मन्त्रयन्तो विनिश्चितं ततो ब्रह्मसभां जग्मुर्मेरो मूर्धनि सर्वसा सर्वं विज्ञापया चक्रो प्रणता परमेष्टिने स विलोक्येन्द्रावायाग्नि निशत्वान्विगता प्रभान् लोकानमङ्गलप्रायान् असुरान् यथा विभुः समाहितेन मनसा संस्फुरन् पुरुषं परम् ओवाचोत्फुल्लवदनो देवान् स्वभगवान् पर अहं भवो यूयमथोऽसुरादयो मनुष्यतिर्यग्धर्मधर्मजातः यस्यावतारान् सकला विसर्जिता व्रजाम सर्वे शरणं तमभ्यां नयश्च बध्यो न च रक्षणीयो नोपेक्षणीयादरणीयपक्ष अथाभिसर्गसतिसंयमार्थं दत्ते रजस्वत्वतमांसकाले अयं च तस्य सतिपालनक्षण सत्त्वं शाणस्य भवाय देहिनां तस्मात् व्रजाम शरणं जगद्गुरुं स्वानां सनोधः सतिसंसुरप्रियः श्रीशुकवाच इत्यावा
सुरान्वेद सहदेविरनन्दम आजितस्य वदं साक्षात् जगामतमस परं तत्रादुष्टस्वरूपाय सतपूर्वाय वे प्रभो सुतिमब्रूत देवीभिर्गीर्भिस्त्वभितेन्द्रिय ब्रह्मवाच विक्रियं सत्यमनन्तमाद्यं गृहास्यं निष्कलम प्रतर्क्यं मनोग्रयानं वचसा निरुक्तं नमामहे देवरं वरेण्यं विपश्यतं प्राणमयोधियात्मना मर्थेन्द्रियाभासमनेन्द्रिय मनिद्रमप्रणं छाया तपो यत्र चक्रद्रपक्षो तमक्षरं खं त्रिगं प्रजामहे अजस्रचक्रं त्वजैर्यमाणं मनोमयं पञ्चदशारमाशु तृणाविविद्यचरमष्टनेवि यदक्षमाहुस्तमृतं प्रपद्ये एकवर्णं तमसवरं ते लोकमव्यक्तमनन्तपारम् पशुपर्णमेनमुपासते योगरथेन धीरा नयस्य कश्चात् यतिर्दतिमायां यथा ययाजनो यतिवेदनार्थं तं निर्जतात्मात्मगुणं परेशां ननाम भूतेषु समं चरन्तम् इमे वयं यत्प्रियेव तन्वा सत्त्वेन बहिरन्तराभिगतं न सूक्ष्मा वृषयश्च विद्महे गतोऽसराद्याधरप्रदाना पादो मह्यं स्वकृतेव यश्च चतुर्विधो यत्र हि भूतसर्ग सवै महापुरुषात्मतन्त्र प्रसीदतां ब्रह्म महाविभूति अम्बस्तु यद्वेतोदारवीर्यं सद्यन्त जीवन चतुर्वर्धमाना लोकाश्रयोता खिलोकपाला प्रसीदतां ब्रह्म महाविभूति सोमं मनो यश्च समामनन्ति दिवोकसाम्ये प्रबन्धायु ईशो नगानां प्रजनप्रजानां प्रसीदतां न स महाविभूति अग्निर्मुखं यश्चतु जातवेदा जातक्रियाकाण्डनिमित्तजन्माः अन्तसमुद्रेण पचन् स्वधातन् प्रसीदतां न स महाविभूति यच्चक्षुरासे तरणे देवयानं त्रयीमेव ब्रह्मणे सदृष्टं द्वारं च मुक्तिरमर्थं च मृत्यु प्रसीदतां न स महाविभूति प्राणादभूति यश्च जराचराणां प्राणाः सहोबलमोजस्य वायु अन्वाससम्राजमिवानगाभयं प्रसीदतां न स महाविभूति श्रोत्रादिशो यश्च दर्शकानि प्रजग्रेकं पुरुषस्य नाभ्रः प्राणेन्द्रियात्मा स्वशरीरकेदं प्रसीदतां न स महाविभूति बलान्महेन्द्रस्त्रिदशाप्रसादामन्योर्गिरीशो दर्शनाद्विरञ्च खेव्यश्च चन्यासृजमेडतः प्रसीदतां न स महाविभूति श्रीवक्षसपितरच्छाया सन्धर्मस्नादि तरपृष्ठतो भूद्योर्यश्च शिष्णो पिरसोपहारात् प्रसीदतां न स महाविभूति विप्रोमुखं ब्रह्मचयश्च गुह्यं राजन्यासीत् भुजोर्बलं च ऊर्वो बिडो जों घृतवेदशूद्रो प्रसीदतां न स महाविभूति लोभोधरात् प्रीतिरुपर्योभूद्यतिर्नस्त प्रसभ्यस्पर्शेन कामार्भ्रुवो यमपक्षमभस्तुकाल प्रसीदतां न स महाविभूति द्रव्यं वयः कर्म गुणान् विशेषं यद्योगमाया वेतानुदन्ति यद्रुविभाव्यं प्रबधापवापं प्रसीदतां न स महाविभूति नमस्ते तस्मापशान्तशक्ते स्वराज्यलाभ प्रतिपूरितात्मने गुणेषु माया रजतेषु वृत्तिभिः न सज्जमानाय नभस्वदूतये सत्त्वं न दर्शयात्मानम् अस्मत्करणगोचरं प्रपन्नानां दुरिक्षूणा सुस्मितं देवमुखाम्बुजं तेस्ते स्वेच्छा तते रूपे काले काले स्वयं विभो कर्म दुर्मिषयं यन्न भगवान् सत्करोति हि क्लेशभूर्यल्पसाराणि कर्माणि विफलानि वा देहिनां विषयार्थानां न तथैवार्पितं त्वयि नामः कर्म कल्पोऽपि विफलायेश्वरार्पितः कल्पे पुरुषस्येष सय्यात्मादयितो हिता यथा हि स्कन्दशाखानां तरोर्मूलावसेचनम् एवमाराधनं विष्णु सर्वे सात्मानश्चि नमस्तुभ्यमनन्ताय दुर्वितर्क्यात्मकर्मणे निर्गुणाय गणेशाय सत्त्वस्थाय च साम्प्रतं जयश्रीमद्भागवत महापुराणे पारमहंस्यां संहितायाम् अष्टमस्कन्धे पंचमोऽध्यायः श्रीराधाकृष्णचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अवतारो हरिर्योऽयं कीर्तयेदन्वहं नरः संकल्पास्तस्य सिद्ध्यन्ति स याति परमां गतिम्।